नमस्कार दोस्तों, संस्कृत समाधान चैनल में आपका स्वागत है। मैं सुरेंद्र खेड़ा एक बार फिर आपके सामने उपस्थित हूँ। ऋग्वेद संहिता, जो कि UGC NET JRF assistant professor Sanskrit के वैदिक विभाग में, वैदिक जो उसकी टॉपिक है, वैदिक इकाई है, उस इकाई से संबंधित जो ऋग्वेद में सूक्तों का संकलन जो किया गया है, उसके संपूर्ण सूक्तों का मूल वाचन लेकर आपको इस एक ही वीडियो में ऋग्वेद के हमारे पाठ्यक्रम में जितने भी सूक्त लगे गए हैं उन सभी का मूल वाचन आपके सामने उपस्थित है। बने रहिए आप हमारे साथ। ऋग्वेद संहिता प्रथम मंडल प्रथम सूक्त, इसका पहला मंडल पहला सूक्त, जिसके ये मंडल नाम जो है इसका अग्नि सूक्त है। इसके देवता अग्नि हैं, ऋषि मधुछंदा, छंद गायत्री है और इसमें 9 मंत्रों का संकलन है। तो इसके 9 मंत्र हैं, इस प्रकार हैं। ओम अग्निमीढे पुरोहितं यज्ञस्य देवमृत्युजं होतारं रत्नधातमम्। ॐ अग्निः पूर्वेभिऋषिभिरीड्यो नूतनैरुत् सदेवाम् एह वक्षति। ॐ अग्निनारैमश्नवत पोषमेव दिवे दिवे यशसं वीरवत्तमम्। ॐ अग्नेयमयज्ञमध्वरं विश्वतः परिभूरसि त इद्देवेषु गच्छति। ॐ अग्निर्होता कविक्रतुः सत्यश्चित्रश्रवस्तमः देवो देवेभिरागमत्। ॐ यदङ्गदाशुषे त्वमग्ने भद्रं करिष्यसि तवेतत् सत्यमङ्गिरः। ॐ उपत्वाग्ने दिवे दिवे दोषावस्तर्धिया वयं नमो भरन्त एमसि। ॐ राजन्तम् अध्वराणां गोपामृतस्य दीदिविं वर्धमानस्वेदमे। ॐ सनः पितेव सूनवे अग्ने सूपायनो भव सचस्वानः स्वस्तये। इस प्रकार यह अग्नि सूक्त के 9 मंत्र हैं। आगे दूसरा जो हमारे सिलेबस में लगा हुआ है वह है वरुण सूक्त। वरुण सूक्त जो कि पहले मंडल का 25वां सूक्त है। इसके देवता वरुण हैं, ऋषि इसके सुनाशेप अजीगर्ति और गायत्री इसमें छंद है। मंत्र संख्या इसमें 21 है। तो शुरू करते हैं वरुण सूक्त। ॐ यच्चिद्धीते विशो यथा प्रादेव वरुणव्रतं मिनीमसि द्यवी द्यवी। ॐ मानो वधाय हत्नवे जिहीडानस्य रीरधः मा हृणानस्य मन्यवे। ॐ विमिढीकायते मनोरथीरश्वं न सन्दितं गीर्विर्वरुणसीमहि। ॐ पराहि मे विमन्यवः पतन्ति वस्य इष्टये वयो न वसतिरुप। ॐ कदाक्षत्रशिर्यं नर्मा वरुणं करामहे मृगीकायो उरुचक्षसम्। ॐ तदत्समानम् आशाते वेनन्ताना प्रयुच्छताः धृतव्रताय दाशुषे। ॐ वेदायो वीनां पदमन्तरिक्षेण पततां वेदनावः समुद्र्याः। ॐ वेदवासो धृतवतो वरुणापस्त्यास्। ॐ वेदमासो धृतवतो द्वादश प्रजावताः वेदाया उपजायते। ॐ वेदवातस्य वर्तनिर्मुरोरिश्वस्य बृहता वेदाये अध्यासते। ॐ निशसाद धृतवर्तो वरुणः पास्त्यास्वा साम्राज्याय सुक्रतुः। ॐ अतो विश्वानि अद्भुतान् चिकित्वान् अभिपश्यति कृतानि याचा कर्त्वा। ॐ सनो विश्वाः सुकृतुरादित्या सुपता करत् प्रणयायुंषि तारिषत्। ॐ बिभ्रद्राप्यं हिरण्ययं वरुणो वस्तनिर्णिजं परिस्पृशो निषेदिरे। ॐ नयं दीप्सन्ति दीप्सवो न द्रुहाणो जनानां न देवम् अभिमातयः। ॐ उतयो मानसेष्वा यशश्चक्रे यसाम्या अस्माकमुदरेष्वा। ॐ परामेयन्ति धीतयो गावो न गव्युतिरनु इच्छन्ति उरुचक्षसम्। ॐ सन्नुर्वोचामहे पुनर्यतो मे मध्वाभृतं होते वक्षरसे प्रियम्। ॐ दर्शं नु विश्वदर्शतं दर्शं रथमधिक्षमिः एताजुषत मे गिरः। ॐ इमं मे वरुणश्रुधि हवमद्या च मृढय त्वां वस्युराचके। ॐ त्वं विश्वस्य मेधिर्दिवश्च गमश्च राजसि सायामनि प्रतिश्रुधि। ॐ उदुत्तमं मुमुग्धि नो विपाशं मध्यमं श्रित अबाधमानि जीवसे। इति वरुण सूक्तः। इस प्रकार ये वरुण सूक्त समाप्त होता है। आगे अगला सूक्त है सूर्य सूक्त, जिसका एड्रेस है ये पहले मंडल का 115वां सूक्त है और इसके ऋषि कुत्स आंगिरस हैं। छंद इसमें त्रिष्टुप है और इसकी मंत्र संख्या 6 है। तो शुरू करते हैं सूर्य सूक्त। ओम चित्रं देवानां मुदगादनीकं चक्षुरमित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्थुसश्च। ॐ सूर्यो देवीम् उषसं रोचमानां मर्यो न योषामभ्येति पश्चात् यत्रा नरो देवयन्तो युगानि वितन्वते प्रतिभद्राय भद्रम्। ॐ भद्रा अश्वा हरितः सूर्यस्य चित्रा एतग्वा अनुमाद्यासः नमस्यन्ते दिव आपृष्ठमस्तु परिद्या वा पृथिवी यन्त्य सद्यः। ॐ तत्सूर्यस्य देवत्वं तन्महित्वं मर्ध्याकर्तोरिविततं संजभार यदेदयुक्तं हरिता सदस्थादरात्रि वासस्तनुते सिमस्मये। ॐ तन्मित्रस्य वरुणस्याविचक्षे सूर्यो रूपं कृणुते द्योरुपस्थे अनन्तमन्यदृषदस्य पादाः कृष्णमन्यद्धरितः संभरन्ति। ॐ अद्या देवा उदिता सूर्यस्य निरङ्घसा पिप्रता निरवद्यात् तन्नो मित्रो वरुणो मम हन्तामदिति सिन्धुः पृथिवी उत द्यौः। इस प्रकार ये सूर्य सूक्त समाप्त होता है। अगला सूक्त है 154वां सूक्त है पहले मंडल का, जिसका नाम है विष्णु सूक्त। विष्णु सूक्त इसका एड्रेस प्रथम मंडल 154वां सूक्त है। इसके ऋषि दीर्घतमा औचत्य हैं और मंत्र इसमें त्रिष्टुप है और इसके मंत्रों की संख्या 6 है। ॐ विष्णोर्नूकं वीर्याणि प्रवोचं यः प्रार्थिवान् विममे रजांसि यो अस्कभायदुत्तरं सदस्थं विचक्रमाणस्त्रेधोरुगायाः। ॐ प्रातद्विष्णुस्तवते वीर्येण मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषु त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वा। ॐ प्रविष्णवे शूषमेतु मर्मगिरिक्षत उरुगायाय वृष्णे य इदं दीर्घं प्रेतं सदस्थमेमोद्रि एको विममे त्रिभृत्पदेभिः। ॐ यस्य त्रिपूर्णा मधुना पादान्यक्षीयमाणा स्वधया मदन्ति य ऊत धातु पृथिवीमुत ध्याम एको दाधार भुवनानि विश्वा। ॐ तदस्य प्रियमभि पाथो अश्यां नरो यत्र देवयवो मदन्ति उरुक्रमस्य स हि बन्धुरित्था विष्णोः पदे परमे मध्व उत्सः। ॐ तावां वस्तून्यश्मसि गमध्यै यत्र गावो भूरिशृङ्गा अयासः अत्राह तद् ऊर्गायस्य वृष्णः पदं परमं पदमवभाति भूरि। इस प्रकार ये पहले मंडल के चार सूक्त अग्नि, वरुण, सूर्य और विष्णु सूक्त ये हमारे सिलेबस में लगे हुए हैं। इसी प्रकार से इसी क्रम में आगे दूसरा मंडल आता है। द्वितीय मंडल के सूक्त है हमारा इंद्र सूक्त। क्या है? इंद्र सूक्त है। इसका एड्रेस है, ये दूसरे मंडल का 12वां सूक्त है और इसके जो ऋषि हैं वो गृत्समद, भार्गव और शौनकः। अर्थात मुख्य रूप से इसमें गृत्समद का ही नाम, गृत्समद ही आता है, भार्गव शौनक नहीं आते हैं। गृत्समद ऋषि हैं इसके और त्रिष्टुप इसमें छंद है। मंत्र संख्या इसमें 15 है। शुरू करते हैं इंद्र सूक्त। ॐ यो जात एव प्रथमो मनस्वान् देवो देवान् क्रतुना पर्यभूषत् यस्य सुष्मा रोदसी अभ्यसेतां निर्मणस्य महिना स जना स इन्द्रः। ॐ यः पृथिवी व्यथमानात् अदृहन्त अद्यः पर्वतान् प्रकुपितान् अरम्णात् यो अन्तरिक्षं विममे वरीयो यो दाभः स इन्द्रः। ॐ यो हत्वा हि अरिणात् सप्तसिन्धून्य योगा उदाज दपधा बलस्य यो अश्मनो अन्तरग्निं जजान संवृक्समत्सु सजना स इन्द्रः। ॐ ये नेमा विश्वा चवना कृतार्यो दासं वर्णमदरं गुहाकः शग्नीव यो जिगीवां लक्षम् आदद् अर्यः पुष्टानि स जना स इन्द्रः। ॐ यम स्मा पृच्छन्ति कुहुसेति घोरम् उते माहुर्नेशौ आस्तित्येनं सो अर्यः पुष्टिर्विज इवा मिनाति सदस्मै धत्त सजना स इन्द्रः। ॐ यो रध्रस्य चोदिताया कृशस्य यो ब्राह्मणो नाधमानस्य कीरे युक्ता ग्राविणो यो विता सुक्षिप्राः सुतसोमस्य सजना स इन्द्रः। ॐ यस्य श्वासा प्रदृशि यस्य गावो यस्य ग्रामः यस्य विश्वे रथासः यः सूर्यं या उषसं जजान यो अपाम नेता स जना स इन्द्रः। ॐ यं क्रन्दसि संयति बिहवेते परे अवर उभया अमित्राः समानं चित्रथमातस्थिवासां नानाहवेते स जना स इन्द्रः। ॐ यस्मान्नरिते विजयन्ते जनासो यं युध्यमाना अवसेहवन्ते यो विश्वस्य प्रतिमानं बभूव यो अच्युतचित्स स जना स इन्द्रः। ॐ यः शश्वतो मह्येनो दधानान् अमन्यमानान् शर्वा जघान या शर्धते अनुदतातिसन्ध्यां यो दस्योर्हन्ता स जना स इन्द्रः। ॐ यः शम्बरं पर्वतेषु क्ष्यन्तं चत्वारिंश्यां सदन्वविन्दत् ओजायमानं यो अहिं जगान दानुं शयानं स जना स इन्द्रः। ॐ यः सप्तरश्मि वृषभस्तु विष्मान् अवासृजत् तर्तवे सप्तसिन्धून् यो रोहिणम् अस्फुरद्वज्रबाहुर्द्यामारोहन्तं स जना स इन्द्रः। ॐ द्यावाचिदस्मै पृथिवी न मेते शुष्माचिद्दस्य पर्वता भयन्ते यः सोमपा निचितो वज्रबाहुर्यो वज्रहस्ता स जना स इन्द्रः। ॐ यः सुनवन्तम् अवति यः पचन्तं यः शशन्तं यः शशमानमूति यस्य ब्रह्मवर्धनं यस्य सोमो यस्येदं राधा स जना स इन्द्रः। ॐ यः सुन्वते पचते दुध्र आचिद्वाजं दर्दर्शि सकिलासि सत्यः वयं त इन्द्र विश्वाः प्रियासः सुविरासो विदधमावदेम इति इंद्रसूक्तः। इस प्रकार दूसरे मंडल का एक इंद्र सूक्त 2-12 लगा हुआ है। अब आते हैं तीसरे मंडल में। तीसरे मंडल का सूक्त है विश्वामित्र नदी संवाद सूक्त। ठीक है, तो कुछ संवाद सूक्त भी लगे हुए हैं। तो इसमें विश्वामित्र नदी संवाद सूक्त है। तो तीसरे अध्याय का 33वां, तीसरे मंडल का कौन सा 33वां सूक्त है, जिसके ऋषि विश्वामित्र और गाथिन हैं, और नदी और इसके जो देवता हैं वो भी विश्वामित्र और नदियाँ अथवा नदियाँ हैं। विश्वामित्र नदी इसके देवता भी हैं और ऋषि भी हैं। मंत्र संख्या इसमें 13 है। मंत्र संख्या इसमें 13 है। और शुरू करते हैं इसका मूल वाचन। तो ओम प्रपर्वतानाम उशति उपस्थादश्वे विशते हासमाने गावेव शुभ्रे मातरा रिहाणे विपाशतुद्री पयसा जवेते। ओम इंद्रेशिते प्रसवं भिक्षमाणे अच्छा समुद्रं रथ्येव याथाः समाराणे उर्मीभिः पिन्वमाने अन्या वामन्यामप्येति शुभ्रे। ओम अच्छा सिंधु मातृतमामयासं व्यपाशमूर्वीं सुभगामगन्म वत्समिव मातरा संरिहाणे समानं योनिमनुसञ्चरन्ति। ओम एना वयं पयसा पिन्वमाना अनियोनिं देवकृतं चरन्ति। न वर्तवे प्रसवः सर्गतक्तः किं योर्विप्रो नद्यो जोहवीति। ओम रमध्वं मे वचसे सौम्याय ऋतावरीरूपमूर्तमेवैः प्रसिन्धुम् अच्छा व्रियति मनीषा वस्युरभे कुशिकस्य सूनुः। ओम इंद्रो अस्मा अर्दद्वज्रबाहुर्वाहन वृत्रं परिधिं नदीनां देवो नयन सविता सुपाणेस्तस्य वयं प्रसवे याम ऊर्वीः। ओम प्रवाच्यं शशुधा वीर्यं तद् इन्द्रस्य कर्म यदहिं विवृश्चित विवज्रेण परिषदो जगाना यन्नापो यदमिच्छमानाः। ओम एतद्वचो जरतरमापि मृष्ठा आयत्ते घोषा अनुत्तरा युगानि उक्थेषु कारोपतनो जुषस्व मानोनेकः पुरुषत्रा नमस्ते। ओम शुस्वारकारवे शृणोथ ययो वो दूरादनसारथेन नीतु नीषु नमध्वं भवता सुपारा अधो अक्षः सिन्धभा श्रोत्याभिः। ओम आते कारो शृण्वामा वाचांसि ययाथ दूरादनसारथेन नीते नंसै पीप्यानेव योषा मर्या एव कन्या शश्वचैते। ओम यदङ्गत्वा भरतः सन्तरयेयुर्गव्यनग्राम इषित इन्द्रजूतः अर्षादः प्रसवा सर्गतक्तः किं your आवे वृणो सुमतिं यज्ञानाम्। ओम अतारिषुर्भरतः गव्यभः समभक्तविप्रः सुमतिं नदीनां प्रपिन्वदम् इष्यन्तिः सुराधा आवक्षणाः पृणध्वं यातशीभम्। ओम उद्व ऊर्मी शम्या हन्त्वापो योक्त्राणि मुञ्चत् मा दुष्कृतो when साज्ञो शूनमारताम्। इस प्रकार से इति विश्वामित्र नदी संवाद सूक्तः। अगला सूक्त है उषा सूक्त। उषा सूक्त है जो तीसरे मंडल का 61वां सूक्त है और इसके ऋषि हैं विश्वामित्र गाथिन, देवता इसके उषा हैं और छंद इसमें त्रिष्टुप है। मंत्र संख्या इसकी कितनी? 7 है। कितनी? 7 है। तो त्रिष्टुप छंद में इसको गाएंगे। उषो वाजेन वाजिनी प्रचेताः स्तोमं जुषस्व गृणतो मघोनिः पुराणी देवी युवतिः पुरंधिरनुवृतं चरसि विश्ववारे। ॐ ऊषो देव्यमर्त्या विभाहि चन्द्ररथा सुनृता ईरयन्ति आत्वा वहन्तु सुयमासो अश्वा हिरण्यवर्णाः पृथुपाजसो ये। ॐ ऊषा प्रतीचि भुवनानि विश्व ऊर्ध्वा तिष्ठस्य अमृतस्य केतुः समानम् अर्थं चरणीयमाना चक्रमिव नव्यस्या बिभृत्स्व। ॐ अवस्युमेव चिन्वती मघोन्यूषा याति स्वसरस्य पत्नी स्वरजनन्ती सुभगा सुदंसा अन्ताद्दिवः पप्रथ आपृथिव्याः। ॐ अच्छा वो देवीं उषसं विभातीं प्रावो भरध्वं नमसा सुवृक्तम् ऊर्ध्वं मदुदा दिवि पाजो अश्रेत्। रोचना रुरुचे प्ररोचना रुचेरन्वसन्द्रिक्। ॐ ऋतावरी दिवो अर्कैर्बोध्या रेवती रोदसी चित्रमस्तात् आयतिमग्र उषसं विभातीं वाममेषि द्रविणं भिक्षमाणाः। ॐ ऋतस्य बुधन उषसा मिषन्यन् वृषा मही रोदसी आविवेश मही मित्रस्य वरुणस्य माया चन्द्रेव भानुं विदधे पुरुत्रा। इति उषस्सूक्ताः। तीसरे मंडल के बाद अब जो हमारे सिलेबस में लगा है वो है पांचवा मंडल। पांचवें मंडल का एक सूक्त है, वह है पर्जन्य सूक्त। क्या है? पर्जन्य सूक्त है। इसका एड्रेस है पांचवें मंडल का 83वां सूक्त है पर्जन्य, जिसके ऋषि अत्रि हैं। कौन है ऋषि? भौमः अत्रि पूरा है, और वैसे अत्रि ही आते हैं, अत्रि इसके ऋषि हैं। छंद इसमें मुख्य रूप से त्रिष्टुप है, और दूसरे चौथे 2 से 4 में जगती, 9वें में अनुष्टुप भी है। ठीक है, तो इसमें मंत्र संख्या जो है वह 10 है। ओम अच्छावद तवसं गीर्विराभिः स्तुतिः पर्जन्या नमसा विवास कनीकृतद्वृषभो जीरदानु रेतो ददात्योषधीषु गर्भम्। ॐ विवृक्षान् हन्त्युत हन्ति रक्षसो विश्वं विभाय भुवनं महावधात् उता नागा ईशते वृष्ण्यावतो यत्पर्जन्यः स्तयनयन् हन्ति दुष्कृताः। ॐ रथीव कषयाश्राम् अविक्षिपिन्ना विर्दूतान् कृते वश्याम् अह दूरात् सिंहस्य स्तनथा धीरते यत्पर्जन्यः कृणुते वश्यं नवाः। ॐ प्रभाता वान्ति पतयन्ति विद्युत् ओषधिर्जिहते पिन्वते स्वः इरा विश्वस्मै भुवनाय जायते यत्पर्जन्यः पृथिवीं रेतसावती। ॐ यस्य वृते पृथिवी नन्नमीति यस्य वृते शफवर्जर्भुरीति यस्य वृत ओषधिर्विश्वरूपाः स नः पर्जन्यः मयि शर्म यच्छ। ॐ दिवो नो वृष्टिमरुतोररिध्वं प्रापिन्वत विष्णु अश्वस्य धाराः अर्वाङ्गे तेन स्तनयितनुनिहपो निषञ्चन्नसुराः पिता नः। ॐ अभिक्रन्द स्तनय गर्भमादधा उदन्वता परिदीया रथेन धृतं सुकर्षं विषितं न्यञ्चं समाभवन्तु उत्पदो निपादाः। ॐ महान्तं कोशमुदचा नेशञ्च स्यन्दन्तां कुल्या विषिता पुरस्तात् घृतेन द्यावा पृथ्वी बिन्धि सुप्रमाणं भवत्याग्न्याभ्यः। ॐ यत्पर्जन्यः कनिकतत् स्तनयन् हंसि दुष्कृताः प्रतीतं विश्वं मोदते यत्किं च पृथिव्यामधि। ॐ अवर्षीर्वर्षमुदुषुगृभाया कृधन्वन्यात्येतवाउ अजीजन ओषधिर्भोजनाय कमुत्प्रजाभ्यो विदो मनीषाम्। इति पर्जन्यसूक्ताः। पांचवें मंडल के बाद अब हमारा लगा है 10वां मंडल, जिसका यह है वैवस्वत यम यमी संवाद सूक्त है। इसमें मंत्र संख्या है 14। इसके ऋषि वैवस्वत यम और वैवस्वत यमी इसके ऋषि हैं, और वैवस्वत यम अथवा वैवस्वत जो यमी हैं, यम यमी ही इसके देवता भी हैं। ठीक है, इसमें त्रिष्टुप छंद है। मंत्र संख्या इसकी 10 है और 10वें मंडल का यह 10वां सूक्त है। तो ओम ओचित सखायं सख्या बवृत्यां तिरः पुरुचिदर्वन् जगन्वान् पितुर्न पातमादधीत वेधा अधिक्षमि प्रतरं दिध्यानः। ॐ नाते सखा सख्यं यवष्टयेत्तत्सल्लक्ष्मा यद्विषरूपा भवाति महेशपुत्रासो असुरस्य वीराः दिवो धार्तार उर्विया परीक्षन्। ॐ उशन्ति घाते अमृतास एतदेकस्य चित्त्यजसं मर्त्यस्य नीते मनो मनसि धायस्मे जन्युः पतिस्तन्वा मा विविश्याः। ॐ न यत्पुरा चक्रिमा कद्धनूनमृता वदन्तो अनृतं रपेम गन्धर्वो अप्सुप्या च योषा सानो नाभिपरमं जामि तन्नो। ॐ गर्भे नूनो जनिता दंपती का देवस्त्वष्टा सविता विश्वरूपः न किरस्य प्रमिनन्ति व्रतानि वेदनावस्य उत्पृथिवी उतद्योः। ॐ को अस्य वेद प्रथमस्यानः क इं ददर्श क इह प्रवोचत बृहन्मित्रस्य वरुणस्य धाम कदुब्रव आहनो वृच्यानिरीन्। ॐ यमस्य मा यं यं काम आगन्समाने ये आगन्समाने योनौ शैशेयाय जायपत्ये तन्नं निरुच्यां विचिद्रिहे वरथ्येव चक्राः। ॐ न तिष्ठन्ति न निमश्येते देवानाम् इष्पस इये चरन्ति अन्येन मदाहनो याहि तूयं तेन विव्रीह्यरथ्येव चक्राः। ॐ रात्रिभिरस्मा आहविर्दशस्येदक्षूरस्य चक्षुर्मुहुरोन्ममीयात् दिवा पृथिव्या मिथुना सबन्धु यमीर्यमस्य बिभ्रादयामि। ॐ आघाता गच्छा अनुत्तरा युगानि यत्र जामयः कृण्वन्न जामि उपवर्व्रीह वृषभाय बहुमान्यमिच्छत्सुभगे पतिं मत। ॐ किं भ्राता सद्यनाथं भवाति किं स्वसाय निर्तिर्निगच्छात् काममूता बहवे तदरपामि तन्वा मे तन्वं सम्पपृग्धिः। ॐ न वा ऊते तन्वा तन्वं सम्पपृच्यां पापमाहुर्यस्वसारं निगच्छात् अन्येन मत्प्रमुदः कल्पयस्व नाते भ्राता सुभगे वष्टयेतत्। ॐ वतो वतासि यमनैव ते मनोहृदयं चाविदाम अन्या किल त्वां कक्ष्येव युक्तं परिष्वजाते लिबुजेव वृक्षम्। ॐ अन्यमुषों त्वम् उत्वां परिष्वजावे जाते लिबुजेव वृक्षम् तस्य वा त्वं मन इच्छा सा तबाधा कृष्णस्व सविदं सुभद्राम् इति यमयमी संवादसूक्ताः। अगला सूक्त है अक्ष सूक्त, जो 10वें मंडल का 34वां सूक्त है। इसमें मंत्र संख्या 14 है। ऋषि इसके कवश एलूश हैं और देवता इसके अक्ष हैं। मंत्र इसमें 14 है। छंद इसमें मिक्स छंद है, त्रिष्टुप भी है, जगती है। ठीक है, इस प्रकार से चलते हैं, शुरू करते हैं अक्ष सूक्त। ओम प्रावेपा मा प्रियतो मादयन्ति प्रवा तेजा इर्णे बर्वृतानाः सोमस्यैव मौजवतस्य भक्षो विविधको जागृविर्हमह्यम् अच्छान्। ॐ नामा मिमेथ न जिहीडा एषा शिवा सखिभ्या उत मह्यमासीत् अक्षस्य अहम एकपरस्य हेतोरनुवृतमाप मपजायामरोधम्। ॐ द्वेष्टि श्वश्रूरपजायारुणद्धि ननाथितो विन्दते मर्डितारम् अश्वस्य जरतो वस्नस्य नाहं विन्दामि कितवस्य भोगम्। ॐ अन्ये जायां परिमृशन्त्यस्य यस्याग्रदद्वेदने वाज्यक्षः पिता माता भ्रातर येन माहुर्न जानीमो नयता बद्धमेतत्। ॐ यदादिध्ये न दविषाण्येभिः परायद्भ्यो अवहीये सखिभ्यः निप्ताश बभ्रवो वाचमकृतम् एमीदेषां निष्कृतं जारिणीव। ॐ सभामेति कितवः पृच्छमानो जेष्यामीति तन्वा शूषुजानः अक्षासो अस्य वितरन्ति कामं प्रतिदीप्ने ददत आकृतानि। ॐ अक्षास इदं कुशिनो नितो दिनो निकृत्वनस्तापनस्तापैष्णवः कुमारादेष्णा जयता पुनर्हणो मध्वा सम्पृक्ता कितवस्य बर्हणा। ॐ त्रिपञ्चाशा क्रीडति व्रात एषां देव इव सविता सत्यधर्मा उग्रस्य चिन्मन्यवेना नमन्ते राजा च देव्यो नम इत्करोति। ॐ नीचा वर्तन्त उपरि स्फुरन्त्य हस्तासो हस्तवन्तं सहन्ते दिव्या अंगारा इर्णे नियुक्ता शीता सन्तो हृदयं निर्दहन्ति। ॐ जाया तप्यते कितवस्य हीना माता पुत्रस्य चरतः क्वस्वित् ऋणा वा बिभ्यद्धनमिच्छमानो अन्येषामस्तमुपनक्तमेति। ॐ स्त्रियं दृष्ट्वाय कितवं ततापान्येषां जायां सुकृतं च योनिं पूर्वाहणे अश्वजानि युजे हि बभ्रूंसो अग्ने रन्ते वृषलः पपाद। ॐ यो वः सेनानिर्महतो गणस्य राजा वृत्तस्य प्रथमो बभूव तस्मै कृणोमि न धनारुणध्मि दशाहं प्राचीस्तदृतं वदामि। ॐ अक्षरमादिभ्यः कृषिमित्कृषस्व वित्ते रमस्व बहुमन्यमानः। तत्र गावः कितवः तत्र जाया तन्मे मीचष्टे सविताय मर्यः। ॐ कृणध्वं खलु मृडता नो मानो घोरेण चरिताभिधृष्णु निवो नु मन्युर्विशतामरातिरन्यो बभ्रूणां प्रथितौन्वस्तु इति अक्षसूक्ताः। इसके बाद लगा है ज्ञान सूक्त। क्या है? ज्ञान सूक्त है 10वें मंडल का 71वां सूक्त है। इसमें त्रिष्टुप और जगती छंद हैं और इसके जो ऋषि हैं वह है बृहस्पति आंगिरस हैं, देवता ज्ञान है। मंत्र संख्या इसमें 11 है। शुरू करते हैं। ओम बृहस्पते प्रथमं वाचो अग्रम यत्प्रेरत नामधेयं दधानाः यदेषां श्रेष्ठं यदरिप्रमासीत् प्रेरणा यदे तदेषा निहितं गुहावि। ॐ सक्तुना सक्तुमिव तितौना पुनन्तो यत्र धीरा मनसा वाचमक्रत अत्रा सखाया सख्यानि जानते भद्रेषां लक्ष्मीर्नियताधिवाची। ॐ यज्ञेन वाचः पदवीयमायन्तामन्वविन्दन्निर्शिषु प्रविष्टां तामाभृत्या विदधु पुरुत्रा तं सप्तारेभा अभिसंनवन्ते। ॐ उतत्वा पश्यन ददर्श वाचमुतत्वा श्रवण श्रोत्येनाम् उतो त्वस्मै तन्वं विशस्त्रे जायेव पत्य उशति सुवासा। ॐ त्वं सख्ये स्थिरीपीतम् आहोनेनं हिन्वन्त्यप्यवाजनेषु अधेन्वाचरति माययैष वाचं शुश्रुवाम् अफलाम् अपुष्माम्। ॐ यस्तित्याज सचिविदं सखायं न तस्य वाच्यपि भागो अस्ति यदीं शृणोत्यलकं शृणोति न हि प्रवेद सुकृतस्य पन्थाम्। ॐ अक्षणवन्तः कर्णवन्तः सखायो मनोजवेषः समाबभूवुः अदग्नास उपकक्षास उत्वे हृदा इव स्नात्वा उत्वे ददृश्रे। ॐ हृदा तष्टेषु मनसो जवेषु हृदा ब्रह्मणा संयजन्ते सखायः अत्राह त्वं बीजुहुर्वेद्याभिरोह ब्राह्मणो विचरन्त्युत्वे। ॐ इमे ये नार्वाङ्गपरश्चरन्ति न ब्राह्मणासो न सुतेकरासः ता एते वाचम् अभिपद्य पापया श्रीस्तन्त्रं तन्वते अप्रजज्ञः। ॐ सर्वे नन्दन्ति यशसा गतेन सभासाहेन सख्या सखायः किल्बिषस्पृतिषर्णे ह्येषामरं हितो भवति वाजिनाय। ॐ ऋचां त्वा पोषमास्ते पपुष्वान् गायत्रं गोत्वो गायति शक्वरीषु ब्रह्मा त्वो विवदति जातवेद्यां यज्ञस्य मात्रां विमिमीत उतत्व इति ज्ञानसूक्तम्। अगला सूक्त है पुरुष सूक्त। इसका एड्रेस है 10वें मंडल का ये 90वां सूक्त है। इसमें 16 मंत्र हैं। इसके ऋषि नारायण हैं, देवता इसके पुरुष हैं और इसमें अनुष्टुप छंद है और अंतिम मंत्र जो है 16वां उसमें त्रिष्टुप छंद है। ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सा भूमिं विश्वतो वृत्त्यातिष्ठत् दशाङ्गुलम्। ॐ पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतस्येशानो यदन्येनातिरोहति। ॐ एतावानस्य महिमातो जायांश पुरुषाः पादो अस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि। ॐ त्रिपादु ऊर्ध्व उदयित पुरुषाः पादो अस्येह भवत् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभिः। ॐ तस्माद् विराड अजायत विराजो अधिपुरुषाः तजातो अत्यरिच्यत् पश्चात् भूमिमथो पुरा। ॐ यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो आस्यासीदाज्यं ग्रीष्म इद्मा शरद्धभिः। ॐ तं यज्ञं बर्हिषि प्रोक्षन् पुरुषमजातमग्रताः तेन देवा अयजन्तः साध्या ऋषयश्च ये। ॐ तस्माद् यज्ञात् सर्वहुतः संभृतं पृषदाज्यं पशून्ताश्चक्रे वायव्यनारण्यान् ग्राम्याश्च ये। ॐ तस्माद् यज्ञात् सर्वहुतः ऋचः सामानि जज्जिरे छन्दांसि जञ्जिरे तस्माद् यजुस्तस्मादजायत। ॐ तस्मादश्वा अजायन्त ये केचोभयादताः गावो ह जज्जिरे तस्मात् तस्माज्जाता अजायवाः। ॐ यत्पुरुषं विदधु कतिधा विकल्पयन् मुखं किमस्य कौ बाहू कारुपादा उच्यते। ॐ ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यः कृतः उरु तदस्य यद्वैश्यः पाद्भ्यां शूद्रो अजायत। ॐ चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखादिन्द्रिश्च अग्निश्च प्राणाद्वायुरजायत। ॐ नाभ्याम् आसीद अन्तरिक्षं शीर्णो द्यौः समवर्तत पाद्भ्यां भूमि दिशा श्रोतात् तथा लोकाम् अकल्पयन्। ॐ सप्तस्यासन् परिधयस्त्रिसप्तः समिधा कृताः देवं यद्यज्ञं तन्वाना अपवर्धनं पुरुषणं पशूम्। ॐ यज्ञेन यज्ञम् अयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते ह नाकं महिमानः सचन्तः यत्र पूर्वे साध्या सन्ति देवाः इति पुरुषसूक्ताः। अगला सूक्त है पुरूरवा उर्वशी संवाद सूक्त। इसका अर्थ है 10वां मंडल 95वां सूक्त है। इसके ऋषि पुरूरवा इसके ऋषि हैं और पुरूरवा इसके उर्वशी भी इसकी ऋषि हैं। इसी प्रकार से पुरूरवा और उर्वशी इसके देवता भी हैं। मंत्र संख्या इसमें 18 है और मंत्र इसमें 18 हैं। शुरू करते हैं मंत्र। ओम हैजाय मनसा तिष्ठ घोरे वाचांसि मिश्रा तृणभावहैनु नानो मंत्रा अनुदितास एते मयस्करन् परतरे च नाहन्। ॐ किमेता वाचा कृणवा तवाहं प्राकरमिषमुषसामग्र्येव पुरुरवः पुनरस्तं परेहि दुरापना वात इवाहमस्मि। ॐ इषु न शिर्ये इषुधे रसना गोषाः सतसा नरंहि अवीरे कृतो विद्यविद्युतन्नोरा नामायुं चिन्तयन्तु धनयाः। ॐ सा वसु ददति श्वशुराय वय उसो यदि वष्टयन्ति गृहात् अस्तं ननक्षे यस्मिन् चाकन्दिवा नक्तं शनितथा वैतसेन। ॐ त्रिस्म महनाश्नथयो वैतसेनोत स्ममेवत्यै प्रणासि पुरुरवो अनुते केतमायं राजा मे वीरतन्वस्तदासीः। ॐ या सजूर्णी श्रेणी शुम्न आपिर्हृदय चक्षुर्न ग्रन्थनी चरण्युः ता अञ्जयो अनुणयो न शश्रूष्यो गावो न धेनवो अनवन्ता। ॐ समिस्मिन् जायमान आसतग्ना उतेम वर्धन् नद्या स्वगूर्ताः महे यत्त्वा पुररवो राणाया वर्धयन् तस्य हत्याय देवाः। ॐ सचा यदाशु जयति षत्काममानुषीषु मानुषे निषेवे अपस्मत्तर सन्ति न भुज्युस्ता अत्र सन्दथ स्पृशो न स्वाहा। ॐ यदासु मर्तो अमृतासु निस्पृंसं क्षोणीभिः कृतभिर्न पृङ्क्ते ता आतयो नाशो तन्वं शुम्भत श्वा अश्वासो न क्रीडयो दन्दशानाः। ॐ विद्युन्न या पतन्ति द्यविदोद्भरन्ति मे अप्याकाम्यानि जनिष्ठो अपो नर्या सुजात प्रोर्वशी तिरत दीर्घमायुः। ॐ जज्जिष इत्था गोपीथ्याय हि तथा तत्पुरवो मा ओजाः अशासं त्वा विदुषी समिस्मिन्नहन्नम आशृणो किं भुग्वदासि। ॐ कदा सूनु पितरं जात इच्छाञ्चक्रान्न अश्रु वर्तयद्विजानन् को दम्पती समनसा बीययोधद यदग्निः श्वशुरेषु दीदयत्। ॐ प्रतिब्रवाणि वर्तयते अश्रुचक्रन्न क्रन्ददाद्यै शिवायै प्रातत्ते हिनवा यत्ते अस्मेय परेय हस्तं नहि मूरमापाः। ॐ सुदेवो अद्य प्रपते धनावृत्परावतं परमां गन्तवाऊ अदाशयित निरतेरुपस्थे धनं वृकारवसासो अद्युः। ॐ पुरुरवो मा मृथा मा प्राप्तो मा त्वा वृकाशो अशिवास उक्षन् न वै स्त्रैणानि सख्यानि सन्ति सालावृकाणां हृदयान्येता। ॐ यदि विरूपाचरं मर्तेष्ववसं रात्रि शरदश्चितस्रः कृतस्य स्तोकं सकृदाहनम् आश्नां तादेवेदं तात्रिपाणाचरामि। ॐ अन्तरिक्षप्रां रजसो विमानिमुपशिक्षामि उर्वशी वसिष्ठः उपत्वा रातिः सुकृतस्य तिष्ठानि हृद्वतस्व हृदयं तप्यते मे। ॐ इति त्वा देवा इम आहुरैढ यथे मे तद्भवसि मृत्युबन्धुः प्रजाते देवान् हविषा यजाति स्वर्ग ऊतमपि मादयासे। इति पुरुरवा उर्वशी संवादसूक्ताः। अथ सरमापणिसूक्ताः। इसका एड्रेस है 10वां मंडल 108वां सूक्त है ये, और इसमें त्रिष्टुप छंद है। मंत्र संख्या इसकी 11 है और शर्मा इसमें पणि असुर और शर्मा देवसुनी इसमें देवता हैं और शर्मा और पणि ही इसके ऋषि भी हैं। ठीक, मंत्र संख्या इसमें 11 है, त्रिष्टुप छंद में है। ओम किमिच्छन्ति शर्मा प्रेदमानद्दूरे ह्यद्वा जुगर्हि पराचैः कास्मे हितिः का परित्यज्ञा आसीत् कथं रसाया अतरः पयांसि। ॐ इन्द्रस्य दूती ऋषितां चरामि म इच्छन्ति प्रणयो निधिन्वः अतिष्कदोभ्यसा तन्न आवत् तथा रसाया अतरं पयांसि। ॐ कीदृङ् इन्द्र सर्मे कादृशी का यस्येदं दूती असरः पराकात् आचा गच्छान् मित्रमेनां दधामाथा गवां गोपतिर्नो भवति। ॐ नाहं तं वेददभ्यं दवत्सं यस्येदं दूती असरं पराकात् न तं गुहन्ति सर्वतो गभीरा हता इन्द्रेण प्रणयाशयध्वे। ॐ इवा गावः सर्मे या ऐच्छ परे देवो अन्तात् सुभगे पतन्ति कस्त एना अवसृजाद युध उत अस्माकम् आयुधा सन्ति तिग्माः। ॐ असेन्यावः पणयो वाचांस निषव्यास्तन्वः सन्तु पापीः अदृष्टो व एतवा अस्तु पन्था बृहस्पतिर्व उभया न मृढात्। ॐ अयं निधि सर्मे अद्रिबुध्नो गोभिर्भिः अश्वेभिर्वसुभिर्नरिष्टाः रक्षन्ति तं पणयो ये सुगोपा रेकुं पदमम् अलकम् आजगन्थ। ॐ एह गमन ऋषयः सोमशिता अयासो अङ्गिरसो नवग्वाः त एतं पूर्वं विभजन्तं गोनाम् एतद्वचः पणयो बमन्नित। ॐ एवा च त्वं शरम आजगन्थ प्रबादिता सहसा दैव्येन स्वसारं त्वां कृणवै मा पुनर्गा अपते गवां सुभगे भजाम। ॐ नाहं वेद भ्रातृत्वं नो स्वस्त्री त्वम् इन्द्रो विदुर अङ्गिरसश्च घोराः गोकामा मे अच्छदन्यदाय पात इतपणयो वरीयाः। ॐ दूरमितपणयो वरीया उद्गावो यन्तु मिनतीरितेन बृहस्पतिर्या अविन्दन्निगूढाः सोमो ग्रावाण ऋषयश्च विप्राः। इति सर्मापणि संवादसूक्ताः। अथ हिरण्यगर्भ सूक्त। अगला सूक्त है हिरण्यगर्भ। इसका एड्रेस है ये 10वें मंडल का 121वां सूक्त है। इसके ऋषि हिरण्यगर्भ प्रजापति हैं और देवता इसके का संज्ञक प्रजापति इसके देवता हैं। छंद इसमें त्रिष्टुप है। मंत्र संख्या इसकी 10 है। ॐ हिरण्यगर्भा समवर्तताग्रे भूतस्य जातः पतिरेक आसीत्। सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम। ॐ य आत्मदा बलदा यस्य विश्व उपासते रशिसं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम। ॐ यः प्राणतो निमिषतो महत्त्वैक इद्राजा जगदो बभूव। य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम। ॐ यस्येमे हिमवन्तो महित्वा यस्य समुद्रं रसया सहाहु यस्येमा प्रदृशो यस्य बाहु कस्मै देवाय हविषा विधेम। ॐ येन द्यौरुग्रा पृथिवी च दृढा येन स्वास्तभितं येन नाकाः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम। ॐ यं क्रन्दसी अवसातस्तभाने अभ्यक्षेतां मनसा रेजमाने यत्राधिसूर उदितो विभाति कस्मै देवाय हविषा विधेम। ॐ आपोहा यद्बृहतीर्विश्वमायन् गर्भं दधाना जनयन्तीरयग्निं ततो देवानां समवर्ततासुरेकः कस्मै देवाय हविषा विधेम। ॐ यश्चेदापो महिना परिपश्यन् दक्षं दधाना जनयन्तीरयज्ञं यो देवेष्वधिदेव एक आसीत् कस्मै देवाय हविषा विधेम। ॐ मानो हिंसि जनिता या पृथिव्या यो वा दिवं सत्यधर्मा जजान यश्चापश्चन्द्राभृतिर्जजान कस्मै देवाय हविषा विधेम। ॐ प्रजापते न त्वदेतानन्यो विश्वा जातानि परिता बभूव यत्कामस्ते जुहुमस्तन्नो अस्तु वयं स्याम पतयोरयीणाम्। अगला सूक्त है वाक् सूक्त, जिसका एड्रेस है ये 10वें मंडल का 125वां सूक्त है। इसमें 8 मंत्र हैं। मंत्र संख्या इसकी 8 है। ऋषि इसके वाक् आवृणी ऋषि हैं। देवता इसकी आत्मा है। और ये 8 मंत्रों वाला सूक्त है। ॐ अहं रुद्रेभिः वसुभिश्चराम्यहम् आदित्यैरुत विश्वदेवैः अहं मित्रावरुणो भाविवर्म्यहम् इन्द्राग्निम् अहम् अश्विनो भा। ॐ अहं सोममहानसं बिभर्म्यहं त्वष्टारमुत पूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते। ॐ अहं राष्ट्रीसङ्गमनी वसूनां चिकित्सी प्रथमा यज्ञानां तामा देवा विदधु पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्तीम्। ॐ मयासो अन्नमत्ति यो विपश्यति यः प्रणिति या ईं शृणोति उक्तम् अमन्तवो मां त उपक्ष्यन्ति श्रुधि श्रुतश्रद्धिवं ते वदामि। ॐ अहमेव सस्यमिव वदामि जुष्टं देवेभिरुत मानुषेभिः यं कामये तं तमुग्रं कृणोमि तं ब्राह्मणं तं ऋषिं तं सुमेधाम्। ॐ अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे शरवे हन्तवाऊ। अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश। ॐ अहं सुवे पितरमस्य मूर्धन् मम योनिरप्सवन्तः समुद्रे ततो वितष्ठे भुवनानुविश्वोतामुं द्यां वर्षणोपस्पृशामि। ॐ अहमेव वात इव प्रवाम्य आरभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यै तावती महिना सम्बभूव इति वाक्सूक्ता। अगला सूक्त है नासदी सूक्त। ये हमारे सिलेबस में ऋग्वेद का अंतिम सूक्त लगा हुआ है। ऋग्वेद का जो सूक्त है जो हमारे सिलेबस में लगा है जो 129वां सूक्त है, नासदी सूक्त। इसके मंत्र संख्या इसकी 7 है। परमेष्ठी प्रजापति इसके ऋषि हैं। देवता भाववृत्तम और परमात्मा अथवा छंद इसका त्रिष्टुप है। और हमारे सिलेबस के हिसाब से ऋग्वेद का ये आखिरी सूक्त लगा हुआ है। तो मंत्र संख्या 7 है इसकी। ओम ना सदासीन्नो सदासीत् तदानीं नासीद्रजो न व्योमा परो यत् किमावरीव कुहकस्य शर्मन्नवः किमासीत् गहनं गभीरम्। ओम न मृत्युरासीद अमृतं न तर्हि न रात्र्या अहना आसीत् प्रकेतम् आनीदवातं स्वदया तदेकं तस्माद्धान्यन्नः परा किं च नास। ॐ तम आसीत् तमसा गूढयग्रे प्रकेतं सलिलं सर्वमा इदं तुच्छयेनाभ अपिहितं यदासीत् तपसस्तन्महिना जायतैकम्। ॐ कामस्तदग्रे समवर्तताधि मनसो रेता प्रथमं यदासीत् ततो बन्धुमसति निरविन्दन् हृदि प्रदिश्या कवयो मनीषा। ॐ तिरश्चिनो विततो रश्मिरेषा मधा सुधा सुदासीत् उपरि सुदासीत् रेतोधा आसन् महिमानम् आसन् स्वधा अवस्थात् प्रेति परस्तात्। ॐ को अद्धा वेद क इह प्रवोचत् कुत आजाता कुत इयं विसृष्टिः अर्वाग्देवा अस्य विसर्जनेन नाथा को यत आवभूव को वेद यत आवभूव। ॐ यं विसृष्टिर्यत आपभूव यदि वा दधे यदि वा न यो अस्याध्यक्षः परमे व्योमन् सो अङ्गवेद यदि वा न वेद इति नासदीय सूक्त समाप्ता। इति ऋग्वेद संहिता। ऋग्वेद के इतने ही सूक्त हमारे सिलेबस में लगे हुए हैं। आपको मैं आशा करता हूँ कि ये हमारा जो मूल वाचन है आपको इन मंत्रों को या मंत्रों के अंशों को कंठस्थ करने में सहायक सिद्ध होगा। इसी उद्देश्य से हमने आपको ऋग्वेद के संपूर्ण सूक्त एक ही स्थान पर एक ही वीडियो में उपलब्ध कराने की कोशिश की गई है। यदि आपको ये हमारा वीडियो आपके लिए सहायतार्थ हो, उपयोगी सिद्ध हो, तो कृपया हमारे चैनल को सब्सक्राइब करें, शेयर करें। धन्यवाद।